श्रीशिवमृत्युरक्षाकारकं कवचं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तो यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं। श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः
कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो
साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः
सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं। श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः
सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद्भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः
न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथा विधि पुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथा विधि पुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ
यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः। सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो। मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा। बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः। सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक्। द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतु। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः। सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः। मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो। ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः। ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा। दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः। अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो। वामदेवः पश्चिमस्यां सदा मे परिरक्षतो। उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक्। इत्थं रक्षाकरं देवी कवचं देवदुर्लभं। प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः। कवचं धारयेद्यस्तो साधको दक्षिणे भुजे। सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं। योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते। पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं। लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते। तद्धारणे महादेवी मृत्युरोगविनाशनम्। एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा। कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः। अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभं। न देयं कस्यचिद्भद्रे यदिच्छेदात्मनो हितं। श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः। सर्वं मे कथितं देव कवचं न प्रकाशितं। मृत्युरक्षाकरं देव सर्वाशुभविनाशनं। कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः। सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो। मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा। बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः। सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक्। द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतो। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः। सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः। सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः। मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो। ॐ जुं सः महाबीज
स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तो यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतो त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तो यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य
पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीदेव्युवाच भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्र्यक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजौ मे परिरक्षतो मृत्युञ्जयस्त्रिबीजात्मा ह्यायो रक्षतु मे सदा बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यक्षरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः सत्र्यक्षरस्वरूपात्मा कोटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतो ॐ जुं सः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणस्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वस्यां परिरक्षतो वामदेवः पश्चिमस्यां सदा मे परिरक्षतो उत्तरस्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सोऽभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तो साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगिनी भूतवेतालाः प्रेतकूष्माण्डपन्नगाः न तस्य हिंसां कुर्वन्ति पुत्रवत्यालयन्ति ते पठित्वाभ्यर्चयेद्देवी यथाविधि पुरःसरं लक्ष्यं च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणे महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितं श्रीक्रियोड्डीशे महातन्त्रराजे देवीश्वर संवादे श्रीशिवमृत्युरक्षाकारकं कवचं श्रीशिवार्पणमस्तु। ॐ श्रीशिवाय नमः।